प्रोहोश्वास्मै पुरोरथमिन्द्राय शूषमर्चताः अभीके चिदुलोककृल् संगे समल् सुवृत्रहाः अस्माकं बोधिचोदिता नभन्दामन्यकेशान्याकाः अधिधन्वसू त्वं सिन्धूरवासृजोधराचो अहन्नहिम् अशत्रुरिन्द्रजज्ञिषे विश्वं पुष्य शिवाहार्यन्तं त्वा परिष्वजामहे नभन्दामन्यकेशान्याकाः अधिधन्वसु विषु विश्वा अरातयोर्यो न शन्तनो धिया अस्तासि शत्रवे वधंयो न इन्द्रजिघांसति या ते रातिर्दधिर्पसुनभन्दामन्यकेशान्याकाः अधिधन्वसु यो न इन्द्राभितो जनो वृकायुरादिदेशति अधस्पदन्तमीङ्कृधि विबाधो असि सा सहिर्नभन्दामन्यकेशान्याकाः अधिधन्वसु यो न इन्द्राभिदासति सनाभिर्यश्च निष्ट्या अवतस्य बलन्तिरमहीवद्यौरधत्मना नभन्दामन्यकेशान्याकाः अधिधन्वसु वयमिन्द्रत्वाय वः सखि त्वमारभामहेः ऋतस्य नः पथा न याति विश्वानि दुरिता नभन्दामन्यकेशान्याकाः अधिधन्वसु अस्मभ्यं सुत्वमिन्द्रतां शिक्षया दोहते प्रतिवरञ्जिरित्रेः अच्छिद्रोऽध्नि पीपयद्यथा नः सहस्रधारापयसा मही गौः।